अथेकषष्टितमोऽध्यायः। श्रीहरये नमः। श्रीशुक उवाच एकैकशः ताः कृष्णस्य पुत्रान् दशबलाः अजीजनत अनवमान् पितुः सर्वात्मसम्पदा गृहात् अपगं वीक्ष्य राजपुत्रेः अच्युतं स्थितं प्रेष्ठं न्यमन्सत स्वं न तत्त्वविदः स्त्रियः चारु अब्जकोशवदन आयतबाहुनेत्र सप्रेमहास वीक्षितबल्गुजल्पैः सम्मोहिता भगवतः न मनो विजेतुं स्वैः विभ्रमैः सम् अशकन्वनिताः विभूम्नः स्मय अवलोकलभदर्शितभावहारी भ्रूमण्डलप्रहितसौरतमन्त्रशौण्डैः पत्न्यस्तु षोडशसाहस्रम् अनङ्गबाणैः यस्य इन्द्रियं विमातुं करणैः शेकुः इत्थं रमापतिमवाप्य रतिं श्रियस्ताः ब्रह्मादयोऽपि न विदुः पदवीं यदीयां वेजुः मुदा अविरतं येदितयानुरागहास अवलोक नवसङ्गमलालसा आद्यम् प्रत्युद्गमासनवरार्कणपादशौच ताम्बूलविश्रमणबीजनगन्धमाल्यैः केशप्रसारशयनस्नपन उपहार्यैः दासीशता अपि विभोः विदधुः स्म दास्यं तासां या दशपुत्राणां कृष्णस्त्रीणां पुरा उदिताः अष्टौ महिष्यः तत्पुत्रान् प्रद्युम्नादीन् गृह्णामि ते चारुदेष्णः सुदेष्णश्च चारुदेहश्च वीर्यवान् सुचारुः चारुगुप्तश्च भद्रचारु तथा अपरः चारुचन्द्रः विचारुश्च चारुश्च दशमो हरेः प्रद्युम्न प्रमुखाः जाता रुक्मिण्यां न अवमाः पितुः भानु सुभानु स्वर्भानु प्रभानु भानुमांस्तथा चन्द्रभानु बृहद्भानु अतिभानु तथा अष्टमः श्रीभानुः प्रतिभानुश्च सत्यभामा आत्मजादश साम्बः सुमित्रः पुरुजित् शतजित् च सहस्रजित् विजयः चित्रकेतुश्च वसुमान् क्रतुः जाम्बवत्या सुताः एते साम्बाद्याः पितृसम्मताः वीरः चन्द्रः श्वसेनश्च चित्रगुरु वेगवान् वृषः आमः शङ्कुः वसु श्रीमान् कुन्तिः नाग्नजितेः सुताः श्रुतः कविः वृषः वीरः सुबाहु भद्र एकलः शान्तिः दर्शः पूर्णमासः कालिन्द्याः सोमकः अवरः प्रघोषः गात्रवान् सिंहः बलः प्रबल ऊर्ध्वगः माद्र्याः पुत्रा महाशक्तिः सः ओजः अपराजितः वृकः हर्षः अनिलः गृध्रः वर्धनः अन्नाद एव च महाशः पावनः वह्निः मित्रविन्दात्मजाक्षुधिः सङ्ग्रामजित् बृहत्सेनः शूरः प्रहरणः अरिजित् जय सुभद्रः भद्रायाः वाम आयुश्च सत्यकः दीप्तिमान् ताम्रतप्त आद्याः रोहिण्याः तनया हरेः प्रद्युम्नाथ च अनिरुद्धः अभूत् रुक्मवत्या महाबलः पुत्र्यां तो रुक्मिणोः राजन् नाम्ना भोजघटे पुरे एतेषां पुत्रपौत्राश्च बभूवुः कोटिशः नृप मातरं कृष्णजातानां सहस्राणि च षोडश राजोवाच कथं रुक्मी अरिपुत्राय प्रादादुहितरं युधि कृष्णेन परिभूतः तं हन्तुं रन्ध्रं प्रतीक्षते एतदाख्याहि मे विद्वन् दिशोको वैवाहिकं मितः अनागतम् अतीतं च वर्तमानम् अतीन्द्रियं विप्रकृष्टं अवहितं सम्यक् पश्यन्ति योगिनः। श्रीशुक उवाच वृतः स्वयंवरे साक्षात् अनङ्गः अङ्गयुतः तया राज्ञः समेता निर्जित्य जहार एकरथः युधि यद्यपि अनुस्मरन् वैरं रुक्मी कृष्ण अवमानितः व्यतरद् भागिनेयाय सुतां कुर्वन् स्वसहु प्रियम् रुक्मिण्याः तनयां राजन् कृतवर्मसुतः बली उपयेमे विशालाक्षीं कन्यां चारुमतीं किल दौहित्राय अनिरुद्धाय पौत्रीं रुक्मे अदात् हरेः रोचनां बद्धवैरो अपि स्वसुः प्रियचिकीर्षया जानन् अधर्मं तद् यौनं स्नेहपाश अनुबन्धनः तस्मिन् अभ्युदये राजन् रुक्मिणी रामकेशवौ पुरं भोजघटं जग्मुः साम्ब प्रद्युम्नकादयः तस्मिन् निवृत्त उद्वाहे कालिङ्गप्रमुखा नृपाः दृप्ताः ते रुक्मिणं प्रोचुः बलं
अच्छैः विनिर्जय अनच्छक्नः हि अयं राजन् अपि तद्व्यसनं महत् इत्युक्तः बलमाहूय तेन अच्छैः रुक्मी अदीव्यत 100,000 अयुतं रामः तत्र आददे पणं तं तु रुक्मी अजयत् तत्र कालिङ्गः प्राहसद्बलं दन्तान् सन्दर्शयन् उच्चैः न अमृष्यत् तद्हलायुधः ततो लक्षं रुक्मी अगृह्णात् तत्र अजयत् बलः जितवान् अहम् इति आह रुक्मी कैतवम् आश्रितः मन्युना क्षुभितः श्रीमान् समुद्र इव पर्मणि जात्या अरुण अक्षः अतिरुषा न्यर्बुदं ग्लहम् आददे तं चापि जितवान् रामः धर्मेण चलम् आश्रितः रुक्मी जितं मया अत्र इमे वदन्तु प्राश्निका इति तद् अब्रवीत् नभो वाणी बलेन एव जितो ग्लहः धर्मतः वचनेन एव रुक्मी वदति वै मृषा ताम् अनादृत्य वैदर्भः दुष्टराजन्यचोदितः सङ्कर्षणं परिहसन् बभाषे कालचोदितः नैव अक्षकोविदाः यूयं गोपालाः वनगोचराः अच्छैः दीव्यन्ति राजानः बाणैश्च न भवादृशाः रुक्मिणा एवम् अधिक्षिप्तः राजभिश्च उपसहासितः क्रुद्धः परिगमुद्यम्य जग्ने तं नृम्णसंसदि कलिङ्गराजं तरसा गृहीत्वा दशमे पदे दन्तान् अपातयत् क्रुद्धः यो अहसत् विवृतैः द्विजैः अन्ये निर्भिन्नबाहुरु शिरसः रुधिर उच्चिताः राजानः दुद्रुवुः भीताः बलेन परिगार्दिताः निगते रुक्मिणी श्याले द अब्रवीत् साधु असाधु वा रुक्मिणी बलयोः राजन् स्नेहभङ्गभयात् हरिः ततो अनिरुद्धं सखसूर्यया वरं व्रतं समारोप्य ययुः कुशस्थले रामादयः भोजकटा दशार्हाः सिद्ध अखिल अर्थाः मधुसूदन आश्रयाः इति श्रीमद्भागवते महापुराणे पारमहंससंहितायां दशमस्कन्धे उत्तरार्धे अनिरुद्धविवाहे रुक्मी वधो नाम 61तमोऽध्यायः। श्रीहरये नमः। अथ 62तमोऽध्यायः। राजोवाच बाणस्य तनयाम् ऊषाम् उपयेमे यदुत्तमः तत्र युद्धम् अभूत् घोरं हरिशङ्करयोः महत् एतत् सर्वं महायोगिन् सम् आख्यातुं त्वम् अर्हसि। श्रीशुकोवाच बाणः पुत्रसतज्येष्ठः बलेः आसीत् महात्मनः येन वामनरूपाय हरये अदायि मेदिनी तस्य औरसः सुतः बाणः शिवभक्तिरतः सदा मान्यः वदान्यः धीमाश्च सत्यसन्धः दृढव्रतः शोणित आख्ये पुरे रम्ये स राज्यम् अकरोत् पुरा तस्य शम्भोः प्रसादेन किङ्करा इव ते अमराः सहस्रबाहुः वाद्येन ताण्डवे अतोषयत् मृडं भगवान् सर्वभूतेशः शरण्यः भक्तवत्सलः वरेण चन्दयामास स तं बभ्रे पुराधिपं स एकदा आह गिरिशं पार्श्वस्थं वीर्ये दुर्मदः किरीटेन अर्कवर्णेन संस्पृशन् तत्पदाम्बुजं नमस्ये त्वां महादेव लोकानां गुरुमीश्वरं पुंसाम् अपूर्णकामानां कामपूर अमर अङ्घ्रिपं दोहो सहस्रं त्वया दत्तं परं भाराय मे अभवत् त्रिलोक्यां प्रतियोद्धारं न लभेत् त्वद्रुते समं खण्डूत्या निभृतैः दोर्भिः युयुत्सुः दिग्गजान् अहम् आद्यायां चूर्णयन् अद्रीं भूतास्ते अपि प्रदुद्रुवुः तच्छ्रुत्वा भगवान् क्रुद्धः केतुस्ते भज्यते यदा तत्त्वदर्पग्नं भवेत् मूढः संयुगं मत्समेन ते इत्युक्तः कुमतिः कृष्टः स्वगृहं प्राविशत् नृप प्रतीक्षन् गिरिश आदेशं स्ववीर्यनशनं कुदीः तस्य उषा नाम दुहितात् स्वप्ने प्राद्युम्निना रथिं कन्या अलभत कान्तेन प्राग् अदृष्टश्रुतेन सा तत्र तम् अपश्यन्ति क्व असि कान्त इति वादिनी सखीना मध्ये उत्तस्थौ विह्वला व्रीडिता वृषं बाणस्य मन्त्री कुम्भाण्डः चित्रलेखा च तत्सुता
बाणस्य मन्त्री कुम्भाण्डः चित्रलेखा च तत्सुता सखी अपृच्छत् सखीम् ऊषां कौतूहलसमन्विता कं त्वं मृगयसे शुभ्रो कीदृशः ते मनोरथः हस्तग्राहं न ते अद्यापि राजपुत्री उपलक्षये। ऊषा उवाच दृष्टः कश्चित् वरः स्वप्ने श्यामः कमललोचनः पीतवासा बृहद्बाहुः योषितां हृदयङ्गमः तमहं मृगे एकान्तं पाययित्वा अधरं मधु क्वापि यातः स्पृहयतीं क्षिप्त्वा मां वृजिर अर्णवे। चित्रलेखा उवाच व्यसनं ते अपकर्षामि त्रिलोक्यां यदि भाव्यते तम् आनेष्ये नरं यस्ते मनोहर्ता तम् आदिश इत्युक्त्वा देवगन्धर्व सिद्धचारणपन्नगान् दैत्यविद्याधरान् यक्षान् मनुजांश्च यथा अलिखत् मनुजेषु च सा वृष्णीन् सूरम् आनकदुन्दुभिं व्यलिकद् रामकृष्णौ च प्रद्युम्नं वीक्ष्य लज्जिता अनिरुद्धं विलिखितं वीक्ष्य ऊषा अवाङ्मुखी ह्रिया असौ इति प्राक् स्मयमाना महीपते। चित्रलेखा तम् आज्ञाय पौत्रं कृष्णस्य योगिनी ययौ विहाय सा राजन् द्वारकां कृष्णपालितां तत्र सुप्तं सुपर्यङ्कं प्रद्युम्नीं योगमास्थिता गृहीत्वा शोणितपुरं सख्ये प्रियम् अदर्शयत् सा च तं सुन्दरवरं विलोक्य मुदित आनना दुष्प्रेक्षे स्वगृहे पुम्बीरेमे प्राद्युम्निना समं परार्घ्यवासः स्रग्गन्ध धूपदीप आसनादिभिः पानभोजनभक्ष्यैश्च वाक्यैः शुश्रूषया अर्चितः गूढः कन्यापुरी शश्वत् प्रवृद्धस्नेहया तया न अहर्गणान् स बुबुधे ऊषया अपहृत इन्द्रियः तां तथा यदुवीरेण भुज्यमानां हतव्रतां हेतुभिः लक्ष्यान् चक्रुः आप्रीतां दुर अवच्छदैः भटाः आवेदयान् चक्रु राजन्स्ते दुहितुः वयं विचेष्टितं लक्षयामः कन्यायाः कुलदूषणम् अनपायिभिः अस्माभिः गुप्तायाश्च गृहे प्रभो कन्याया दूषणं पुंभिः दुष्प्रेक्षाया न विद्महे ततः प्रव्यतितः बाणः दुहितुः श्रुतदूषणः त्वरितः कन्यक आगारं प्राप्तः अद्राक्षीत् यदूद्वहं कामात्मजं तं भुवनैकसुन्दरं श्यामं पिशङ्ग अम्बरम् अम्बुजेक्षणं बृहद्भुजं कुण्डलकुन्तलत्विषा स्मित अवलोकेन च मण्डित आननं दिव्यन्तमच्चैः प्रियया अभिनृम्णया तदङ्गसङ्गस्थनकुङ्कुमस्रजं बाह्वोः ददानं मधुमल्लिकाश्रितं तस्य अग्रे आसीनम् अपेक्ष्य विस्मितः स तं प्रविष्टं मृतमात्मा तथायिभिः भटैः अनेकैः अवलोक्य माधवः उद्यम्य मौर्वं परिगं व्यवस्थितः यथा अन्तकः दण्डधरः जिगांसया जिगृक्षया तान् परितः प्रसर्पतः शृणु यथा सूकरयूतपः अगनत् ते हन्यमानाः भवनाद् विनिर्गता निर्भिन्न मूर्ध ऊरुभुजाः प्रदुद्रुवुः तं नागपाशैः बलिनन्दनः बलि घ्नन्तं स्वसैन्यं कुपितः बबन्धः ऊषाभृशं शोकविषादविह्वला बन्धं निशम्य अश्रुकलाक्षी अरौदिशीत इति श्रीमद्भागवते महापुराणे पारमहंससंहितायां दशमस्कन्धे उत्तरार्धे अनिरुद्ध बन्धो नाम 62तमोऽध्यायः। श्रीहरये नमः। अथ 63तमोऽध्यायः। श्रीशुक उवाच अपश्यतां च अनिरुद्धं तद्बन्धूनां च भारत 4 वार्षिका मासाः वितीयुः अनुशोचतां नारदातु तद् उपाकर्ण्य वार्तां बद्धस्य कर्म च प्राययुः शोणितपुरं विष्णयः कृष्णदेवताः प्रद्युम्नः युधानश्च गदः साम्बः सारणः नन्द उपनन्दभद्राद्याः रामकृष्ण अनुवर्तिनः अक्षौहिणीभिः 12 समेताः सर्वतो दिशं रुरुदुः बाणनगरं समन्तात् सात्वत ऋषभाः भज्यमान पुर उद्यान प्राकार अट्टालगोपुरं प्रेक्षमाणः ऋषाविष्टः तुल्यसैन्यः अभिनिर्ययौ
बाणार्थे भगवान् रुद्रः ससुतैः प्रमतैः वृतः आरुह्य नन्दिवृषभं युयुधे रामकृष्णयोः आसीत् सुतुमिलं युद्धम् अद्भुतं रोमहर्षणं कृष्णशङ्करयोः राजन् प्रद्युम्न गुहयोः अपि कुम्भाण्डकूपकर्णाभ्यां बलेन सह संयुगः साम्बस्य बाणपुत्रेण बाणेन सह सात्यकेः ब्रह्मादयः सुराधीशाः मुनयः सिद्धचारणाः गन्धर्व अप्सरसयक्षाः विमानैः द्रष्टुमागमन् शङ्कर अनुचरान् शौरिः भूतप्रमथगुह्यकान् डाकिनीः यातुदानांश्च वेताळान् स विनायकान् प्रेत मातृपिशाचांश्च कूष्माण्डान् ब्रह्मराक्षसान् द्रावयामास तीक्ष्ण अग्रैः शरैः शार्ङ्गधनुः च्युतैः पृथग्विधानि प्रायुङ्क्त पिनाकी अस्त्राणि शार्गिणे प्रत्यस्त्रैः शमयामास शार्ङ्गपाणिः अविस्मितः ब्रह्मास्त्रस्य च ब्रह्मास्त्रं वायव्यस्य च पार्वतम् आग्नेयस्य च पार्जन्यं नैजं पाशुपतस्य च मोहयित्वा तु गिरिशं जृम्भण अस्त्रेण जृम्भितं बाणस्य पृतनां शौरिः जगान असि गदा इषुभिः स्कन्दः प्रद्युम्न बाण ओगैः अर्ध्यमानः समन्ततः असृग्विमुञ्चन् गात्रेभ्यः शिखिना अपाक्रमत् अर्णात् कुम्भाण्डः कूपकर्णश्च पेततुः मुसल अर्दितौ दुद्रुवुस्तद् अनेकानि हतनाथानि सर्वतः विशीर्यमाणां स्वबलं दृष्ट्वा बाणः अति अमर्शनः कृष्णम् अभ्यद्रवत्सङ्गे रति हित्वा एव सात्यकिं धनुंषि आकृष्य युगपत् बाणः 500 वै एक अस्मिन् शरौ द्वौ सन्ददे रणदुर्मदः तानि चिच्छेद भगवान् धनुंषि युगपत् हरिः सारथिं रथम् अश्वांश्च हत्वा शङ्खम् अपूरयत् तन्माता कोटरा नाम नग्ना मुक्तशिरोरुहा पुरः अवतस्ते कृष्णस्य पुत्रप्राणरिरक्षया ततः तिर्यङ्मुखः नग्नाम् अनिरीक्षन् गदाग्रजः बाणश्च तावद्विरतः छिन्नधन्वा अविशत्पुरं विद्राविते भूतगणे ज्वरस्तु त्रिशिराः त्रिपात् अभ्यधावत दाशार्हं दहन्निव दिशो दश अथ नारायणः देवः तं दृष्ट्वा व्यसृजज्वरं माहेश्वरः वैष्णवश्च युयुधाते ज्वरौ उभौ माहेश्वरः सम् आक्रन्दन् वैष्णवेन बल अर्दितः अलब्ध्वा अभयम् अन्यत्र भीतः माहेश्वरः ज्वरः शरणार्थी ऋषिकेशं तुष्टाव प्रयत अञ्जलिः ज्वर उवाच नमामि त्वामनन्दशक्तिं परेशं सर्वात्मानं केवलं ज्ञप्तिमात्रं विश्व उत्पत्तिस्थान संरोधहेतुं यत्तद् ब्रह्मलिङ्गं प्रशान्तं कालः दैवं कर्म जीवः स्वभावः द्रव्यं क्षेत्रं प्राण आत्मा विकारः तत्सङ्गातः बीजरोगप्रवाहः त्वन्माया एषा तन्निषेधं प्रपद्ये नानाभावैः लीलया एव उपपन्नैः देवान् साधून् लोकसेतून् बिभर्षि हंसि उन्मार्गान् हिंसया वर्तमानान् जन्म एतत्ते वारहाराय भूमेः तप्तो अहं ते तेजसा दुस्सहेन शान्त उग्रेण अत्युल्बणेन ज्वरेण तावत्तापः देहिनां ते अङ्घ्रिमूलं न सेवेरन् यावद् आशा अनुबद्धाः श्रीभगवानुवाच त्रिशिरः ते प्रसन्नो अस्मि वेतु ते मज्ज्वरात् भयं यो नौ स्मरति संवादं तस्य त्वत् न भवेत् भयम् इत्युक्तः अच्युतम् आनम्य गतः माहेश्वरः ज्वरः बाणस्तु रथमारूढः प्रागात् योत्स्यन् जनार्दनं ततो बाहुसहस्रेण नाना आयुधधरः असुरः मुमोच परमक्रुद्धः बाणां चक्रायुधे नृप तस्य आस्यतः अस्त्राणि
असकृत् चक्रेण क्षुरनेमिना चिच्छेद भगवान् बाहून् शाखा इव वनस्पतेः बाहुषु छिद्यमानेषु बाणस्य भगवान् भवः भक्त अनुकम्पी उपव्रज्य चक्रायुधम् अभाषत। श्रीरुद्र उवाच त्वं हि ब्रह्म परमं ज्योतिः गूढं ब्रह्मणि वाङ्मये यं पश्यन्ति अमलात्मानः आकाशम् इव केवलं नाभिर्नभो अग्निमुखम् अम्बुतेरेतः द्यौः शीर्षमाशा श्रुतिः अङ्घ्रिः उर्वीं चन्द्रः मनः यस्य दृक् अर्कम् आत्मा अहं समुद्रः जठरं भुजः इन्द्रः रोमाणि यस्य ओषधयः अम्बुवाहाः केशाः विरिञ्जः दिशना विसर्गः प्रजापतिः हृदयं यस्य धर्मः स वै भवान् पुरुषः लोककल्पः तव अवतारो अयम् अकुण्ठधामन् धर्मस्य गुप्तै जगतो भवाय वयं च सर्वे भवता अनुभाविताः विभावयामः भुवनानि सप्त त्वमेक आद्यः पुरुषः अद्वितीयः तुर्यः स्वदृक् हेतुः अहेतुः ईशः प्रतीयसे अतापि यथा विकारं स्वमायया सर्वगुणप्रसिद्ध्यै यथा एव सूर्यः पिहितः छायया स्वया छायां च रूपाणि च संचकास्ति एवं गुणेन अपिहितः गुणांस्त्वम् आत्मप्रदीपः गुणिनश्च भूमन् यन्माया मोहितधियः पुत्रधारग्रहादिषु उन्मज्जन्ति विमज्जन्ति प्रसक्ताः वृजिन अर्णवे देवदत्तम् इमं लब्ध्वा नृलोकम् अजितेन्द्रियः यो न आद्रियेत त्वत्पादौ स शौचः हि आत्मवञ्चकः यः त्वां विसृजन्ते मर्त्यः आत्मानं प्रियमीश्वरं विपर्यया इन्द्रियार्थ अर्थं विषम् अत्ति अमृतं त्यजन् अहं ब्रह्मा अथ विबुधाः मुनयश्च अमलाशयाः सर्वात्मना प्रपन्नाः त्वाम् आत्मानं प्रेष्ठमीश्वरं तं त्वां जगत्स्थिति उदय अन्तहेतुम् समं प्रशान्तं सुहृदात्मदैवम् अनन्यमेकं जगदात्मकेतं भव अपवर्गाय भजामदेवम् अयं मम इष्टः दयितः अनुवर्ती मया अभयं दत्तम् अमुष्यदेव सम्पाद्यतां तद्भवतः प्रसादः यथा हि ते दैत्यपतौ प्रसादः श्रीभगवानुवाच यद् आत भगवन् त्वत् नः करवाम प्रियं तव भवतः यद्व्यवसितं तन्मे साधु अनुमोदितम् अवध्यो अयं मम अपि एष वैरोचनिसुतः असुरः प्रह्लादाय वरो दत्तः न वद्यः मे तव अन्वयः दर्प उपशमनाय अस्य प्रवृक्णा बाहवो मया सूदितं च बलं भूरि यच्च भारायितं भुवः चत्वारो अस्य भुजाः शिष्टाः भविष्यन्ति अजरामराः पार्षदमुख्यः भवतः न कुतश्चित् भयः असुरः इति लब्ध्वा अभयं कृष्णं प्रणम्य शिरसा असुरः प्राद्युम्निं रथम् आरोप्य स वध्वा सम् उपानयत् अच्छौहिन्या परिवृतं सुभासः सम् अलङ्कृतं सपत्नीकं पुरस्कृत्य ययौ रुद्र अनुमोदितः स्वराजधानीं समलङ्कृतां ध्वजैः सतोरणैः उच्चितमार्गचत्वरां विवेशशङ्खानकदुन्दुभिस्वनैः अभ्युद्यत पौरसुहृद्विजातिभिः य एवं कृष्णविजयं शङ्करेण च संयुगं संस्मरेत् प्रातरुत्थाय न तस्य स्यात् पराजयः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे अनिरुद्ध आनयनं नाम 363तमोऽध्यायः। श्रीहरये नमः। अथ 64तमोऽध्यायः। श्रीशुक उवाच एकदा उपवनं राजन् जग्मुः यदुकुमारकाः विहर्तुं साम्ब प्रद्युम्न चारुबानो गदादयः क्रीडित्वा सुचिरं तत्र विचिन्वन्तः पिपासिताः जलं निरुदिके कूपे ददृशुः सत्वम् अद्भुतं कृकलासं गिरिनिभं वीक्ष्य विस्मितमानसाः तस्य च उद्धरणे यत्नं चक्रुः ते कृपया अन्विताः चर्मजैः तान्तवैः पाशैः बद्ध्वा पतितम् अर्भकाः न अशक्नुवन् सम् उद्धर्तुं कृष्णाय आचख्युः उत्सुकाः
तत्र आगत्य अरविन्दाक्षः भगवान् विश्वभावनः वीक्ष्य उज्जहार वामेन तं करेण स लीलया स उत्तमश्लोककर अभिमृष्टः विहाय सद्यः कृकलासरूपं सन्तप्तचामीकरचारुवर्णः स्वर्ग्यम् अद्भुत अलङ्करण अम्बरस्रक् पप्रच्छ विद्वान् अपि तन्निदानं जनेषु विख्यापयितुं मुकुन्दः कः त्वं महाभाग वरेण्यरूपः देव उत्तमं त्वां गणयामि नूनं दशामि मां वा कथमेन कर्मणा सम्प्रापितः अस्ति अतदर्हः सुभद्र आत्मानमाख्याहि विवित्सतां नः यन्मन्यसे नः क्षमम् अत्र वक्तुं श्रीशुकुवाच इति स्म राजा सम्पृष्टः कृष्णेन अनन्तमूर्तिना माधवं प्रणिपत्य आह किरीटेन अर्कवर्चसा नृग उवाच नृग नाम नरेन्द्रः अहम् इक्ष्वाकुतनयः प्रभो दानिषु आख्यायमानेषु यदि ते कर्णम् अस्पृशन् किं नो ते अविदितं नाथ सर्वभूतात्मसाक्षिणः कालेन अव्याहतदृशः भक्ष्ये अतापि तव आज्ञया यावत्यः सिकता भूमेः यावत्यः दिवि तारकाः यावत्यः वर्षधाराश्च तावतीः अददां स्मगाः पयस्विनी तरुणीः शीलरूपगुण उपपन्नाः कपिला हेमशृङ्गीः न्याय अर्जिताः रूप्यकुराः सवत्साः दुकूलमालाभरणाः ददौ अहम् सुअलङ्कृतेभ्यः गुणशीलवद्भ्यः सीदत्कुटुम्बेभ्यः ऋतव्रतेभ्यः तपश्रुतब्रह्मवधान्य सद्भ्यः प्राधाम्युवभ्यः द्विजपुङ्गवेभ्यः गोभूहिरण्य आयतन अश्वहस्तिनः कन्याः सदासीः तिलरूप्यशम्याः वासांसि रत्नानि परिच्छदान् रथान् इष्टं च यज्ञैः चरितं च पूर्तं कस्याश्चित् द्विजमुख्यस्य भ्रष्टा गौः मम गोदने सम्पृक्ताः अविदुषा सा च मया दत्ता द्विजातये तां नीयमानां तत्स्वामी दृष्ट्वा उवाच मम इति प्रतिग्राह्य आह नृगो मे दत्तवान् इति विप्रौ विवदमानौ माम् ऊचतुः स्वार्थसाधको भवान् दाता अपहर्ता इति तच्छ्रुत्वा मे अभवद्भ्रमः अनुनीतौ उभौ विप्रौ धर्मकृष्णगतेन वै गवां लक्षं प्रकृष्टानां दास्यामि येषा प्रदीयतां भवन्तौ अनुगृह्णीतां किङ्करस्य अभिजानतः समुदरथ मां कृष्णात् पतन्तं निरये अशुचौ न अहं प्रतीचे वै राजन् इत्युक्त्वा स्वामी अपाक्रमत् न अन्यद्गवाम् अपि अयुतम् इच्छामि इति अपरो ययौ एतस्मिन् अन्तरे याम्यैः दूतैः नीतः यमक्षयं यमेन पृष्टः तत्र अहं देवदेव जगत्पते पूर्वं त्वम् अशुभं भुङ्क्षे अत अहो नृपते शुभं न अन्तं दानस्य धर्मस्य पश्ये लोकस्य भास्वतः पूर्वं देव अशुभं भुञ्जे इति प्राह पत इति सः तावद् अद्राक्षम् आत्मानं कृकलासं पतन् प्रभो ब्रह्मण्यस्य वदान्यस्य तव दासस्य केशव स्मृतिः न अद्यापि विध्वस्ता भवत् सन्दर्शन अर्थिनः सत्वं कथं मम विभो अक्षिपतः परात्मा योगेश्वरैः श्रुतिदृशाम् अमलहृत् विभाव्यः साक्षात् अधोक्षज उरुव्यसन अन्धबुद्धेः स्यात् मे अनुदृश्य इह यस्य भव अपवर्गः देवदेव जगन्नाथ गोविन्द पुरुषोत्तम नारायण हृषीकेश पुण्यश्लोक अच्युत अव्यय अनुजानीहि मां कृष्णयान्तं देवगतिं प्रभो यत्र क्वापि सतश्चेतः भूयात् मे त्वत्पद आस्पदं नमस्ते सर्वभावाय ब्रह्मणे अनन्तशक्तये कृष्णाय वासुदेवाय योगानां पदये नमः इत्युक्त्वा तं परिक्रम्य पादौ स्पृष्ट्वा स्वमौलिना अनुज्ञातः विमान अग्रयम् आरुहत् पश्यतां नृणां कृष्णः परिजनं प्राह भगवान् देवकीसुतः ब्रह्मण्यदेवः धर्मात्मा राजन्यान् अनुशिक्षयन् दुर्जरं वद ब्रह्मस्वं भुक्तम् अग्नेः मनागपि तेजीयसः अपि किम् उत
राज्ञाम् ईश्वरमानिनां न अहं हालाहलं मन्ये विषं यस्य प्रतिक्रिया ब्रह्मस्वं हि विषं प्रोक्तं न अस्य प्रतिविधिः भुवि हिनस्ति विषम् अत्तारं वह्निः अग्निः प्रशाम्यति कुलं समूलं दहति ब्रह्मस्व अरणिपावकः ब्रह्मस्वं दुर अनुज्ञातं भुक्तं हन्ति त्रिपूरुषं प्रसह्यतु बलात् भुक्तं दश पूर्वान् दश अपरान् राजानः राजलक्ष्मी अन्धाः न आत्मपातं विचक्षते निरयं ये अभिमन्यन्ते ब्रह्मस्वं साधु बालिशाः गृह्णन्ति यावतः पांसून् क्रन्दताम् अश्रुबिन्दवः विप्राणां हृतवृत्तीनां वदान्यानां कुटुम्बिनां राजानः राजकुल्याश्च तावतः अब्दान् निरङ्कुशाः कुम्भीपाकेषु पच्यन्ते ब्रह्मदाय अपहारिणः स्वदत्तां परदत्तां वा ब्रह्मवृत्तिं हरेत् च यः 60 वर्षसहस्राणि विष्ठायां जायते कृमिः न मे ब्रह्मधनं भूयात् यद् गृध्वा अल्पायुषः नराः पराजिताश्च च्युताः राज्यात् भवन्ति उद्वेजिनः अहयः विप्रं कृत आगसामपि नैव दृह्यत मामकाः ग्रन्थं बहुशपन्तं वा नमस्कुरुत नित्यशः यथा अहं प्रणवे विप्रान् अनुकालं समाहितः तथा नमत यूयं च यः अन्यथा मे स दण्डभाक् ब्राह्मण अर्थाः हि अपहृतः हर्तारं पातयति अधः अजानन्दम् अपि हि येनं नृगं ब्राह्मण गौः इव एवं विश्राव्य भगवान् मुकुन्दः द्वारक ओकसः पावनः सर्वलोकानां विवेश निजमन्दिरम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे नृग उपाख्यानं नाम 64तमोऽध्यायः। श्रीहरये नमः। अथ 65तमोऽध्यायः। श्रीशुकोवाच बलभद्रः कुरुश्रेष्ठ भगवान् रथमास्थितः सुहृद्दिदृक्षुः उत्कण्ठः प्रययौ नन्दगोकुलं परिष्वक्तश्चिरोत्कण्ठैः गोपैः गोपीभिः एव च रामः अभिवाद्य पितरौ आशीर्भिः अभिनन्दितः चिरं नः पाहि दाशार्हः स अनुजः जगदीश्वरः इति आरोप्य अङ्कम् आलिङ्ग्य नेत्रैः शिशिचतुः जलैः गोपवृद्धांश विधिवत् यविष्टैः अभिवन्दितः यथा वयः यथा सख्यं यथा सम्बन्धम् आत्मनः समुपेत्य अथ गोपालान् हास्य हस्तग्रहादिभिः विश्रान्तं सुखमासीनं पप्रच्छुः पर्युपागताः पृष्ठाश्च अनामयं स्वेषु प्रेमगद्गदया गिरा कृष्णे कमलपत्राक्षे सन्न्यस्त अखिलराधसः कच्चिन्नः बान्धवा राम सर्वे कुशलमासते कच्चित् स्मरथ नः राम यूयं दारसुता अन्विताः दिष्ट्या कंसः हतः पापः दिष्ट्या मुक्ताः सुहृज्जनाः निहत्य निर्जित्य रिपून् दिष्ट्या दुर्गं समाश्रिताः गोप्यः हसन्त्यः पप्रच्छुः रामसन्दर्शन आदृताः कच्चित् आस्ते सुखं कृष्णः पुरस्त्रीजनवल्लभः कच्चित् स्मरति वा बन्धून् पितरं मातरं च सः अपि असौ मातरं द्रष्टुं सकृत् आगमिष्यति अपि वा स्मरते अस्माकम् अनुसेवा महाभुजः मातरं पितरं भ्रातॄन् पतीन् पुत्रान् श्वश्रूः अपि यदर्थे जहिमदाशार्ह दुस्तजान् स्वजनान् प्रभो ताः नः सद्यः परित्यज्य गतः सञ्चिन्न सौहृदः कथं नु तादृशं स्त्रीभिः न श्रद्धीयेत भाषितं कथं नु गृह्णन्ति अनवस्थित आत्मनः वचः कृतघ्नस्य बुधाः पुरस्त्रियः गृह्णन्ति वै चित्रकथस्य सुन्दर स्मित अवलोक उच्छ्वसित स्मरातुराः किं नः तत्कथया गोप्यः कथाः कथयत अपराः याति अस्माभिः विना कालः यदि तस्य तथैव नः इति प्रहसितं शौरेः जल्पितं चारुवीक्षितं गतिं प्रेम परिष्वङ्गं
स्मरन्त्यः रुरुदुः स्त्रियः सङ्कर्षणः ताः कृष्णस्य सन्देशैः हृदयङ्गमैः सान्त्वयामास भगवान् नाना अनुनयकोविदः 2 मासौ तत्र च अवासीत् मधुं माधवमेव च रामः क्षपासु भगवान् गोपीनां रतिमावहन् पूर्णश्चन्द्रकलामृष्टे कौमुदी गन्धवायुना यमुना उपवने रेमे सेविते श्रीगणैः वृतः वरेण प्रेषिता देवी वारुणी वृक्षकोटरात् पतन्ति तद्वनं सर्वं स्वगन्धेन अध्यवासयत् तं गन्धं मधुधारायाः वायुना उपकृतं बलः आग्राय उपगतः तत्र ललनाभिः समं पपौ उपगीयमानचरितः वनिताभिः कलायुधः वनेषु व्यचरच्छीभः मदविह्वललोचनः स्त्री स्रग्वी एककुण्डलः मत्तः वैजयन्त्या च मालया बिभ्रत् स्मितमुक्काम्बोजं स्वेदप्रालेयभूषितं स आजुहाव यमुनां जलक्रीडार्थम् ईश्वरः निजं वाक्यं मनादृत्य मत्त इति आपगां बलः अनागतां हल अग्रेण कुपितः विचकर्षः पापे त्वं मामवज्ञाय यन्न आयासि मया आहुता नेष्ये त्वां लाङ्गूल अग्रेण शतदा कामचारिणी एवं निर्भर्त्सिता यमुना यदुनन्दनम् उवाच चकिता वाचं पतिता पादयोः नृप राम राम महाबाहो न जाने तव विक्रमं यस्य एक अंशेन विधृता जगति जगतः पते परं भावं भगवतः भगवान् माम् अजानति मोक्तुम् अर्हसि विश्वात्मन् प्रपन्नं भक्तवत्सल ततो व्यमुञ्चत् यमुनां याचितः भगवान् बलः विजगाः जलं स्त्रीभिः करेणुभिः इव इबराट् कामं विकृत्य सलिलात् उत्तीर्णाय असित अम्बरे भूषणानि महार्घाणि ददौ कान्तिः शुभां सृजं वासित्वा वाससी नीले बालाम् आमुच्य काञ्चनीं रेजे सुअलङ्कृतः लिप्तः माघेन्द्र इव वारणः अद्यापि दृश्यते राजन् यमुना आकृष्टवर्त्मना बलस्य अनन्तवीर्यस्य वीर्यं सूचयति इव हि एवं सर्वा निशाः याताः एक एव रमतः व्रजे रामस्य चित्तस्य माधुर्यैः व्रजयोषिताम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे बलदेवविजये यमुनाकर्षणं नाम 65तमोऽध्यायः। श्रीहरये नमः। अथ 66तमोऽध्यायः। श्रीशुक उवाच नन्दव्रजं गते रामे करुष अधिपतिः नृप वासुदेवो अहम् इति अज्ञः दूतं कृष्णाय प्राहिणोत् त्वं वासुदेवः भगवान् अवतीर्णः जगत्पतिः इति प्रस्तोभितः बालैः मेने आत्मानम् अच्युतं दूतं च प्राहिणोत्मन्दः कृष्णाय अव्यक्तकर्वर्त्मने द्वारकायां यथा बालः नृपः बालकृतः अबुधः दूतस्थो द्वारकां येत्य सभायाम् आस्थितं प्रभुं कृष्णं कमलपत्राक्षं राजसन्देशमब्रवीत् वासुदेवः अवतीर्णः अहम् एक एव न च अपरः भूतानाम् अनुकम्पार्थं त्वं हि मिता अभिधां त्यज यानि त्वम् अस्मच्चिह्नानि मौढ्यात् विवर्षि सत्वतः त्यक्त्वा ये हि मां त्वं शरणं नो चेद् देहि मम आहवम्। श्रीशुक उवाच कत्थनं तद् उपाकर्ण्य पौण्ड्रकस्य अल्पमेधसः उग्रसेन आदयः सभ्याः उच्चकैः जगसुः तदा उवाच दूतं भगवान् परिहासकथामनो उत्स्रक्ष्ये मूढचिह्नानि यैः त्वम् एवं विकत्तसे मुखं तदपिदाय अज्ञः कङ्कगृध्रवटैः वृतः शयिष्यसे हतः तत्र भविता शरणं शृणाम् इति दूतः तदाक्षेपं स्वामिने सर्वमाहरत्। कृष्णो अपि रथमास्ताय काशीम् उपजगामः पौण्ड्रको अपि तद् उद्योगम् उपलभ्य महारथः अक्षौहिणीभ्यां संयुक्तः निश्चक्राम पुरादृतं तस्य काशीपतिः मित्रं पाष्णिग्राहः अन्वयात् नृप अक्षौहिणीभिः तिसृभिः अपश्यत् पौण्ड्रकं हरिः शङ्ख अरि असि गदा श्रीवत्सादि उपलक्षितं बिभ्राणं कौस्तुभमणिं वनमाला विभूषितं कौशेयवाससी पीते वसानं गरुडध्वजम् अमूल्यमौळि आभरणं स्फुरत् मकरकुण्डलं दृष्ट्वा तम् आत्मनः तुल्य वेषं कृत्रिमम् आस्थितं
यथा नठं रङ्गगतं विजहास भृशं हरिः शूलैः गदाभिः परिगैः शक्तिरुष्टिप्रासतोमरैः असिभिः पट्टिशैः बाणैः प्राहरत अरयः हरिं कृष्णस्तु तत्पौण्ड्रककाशिराजयोः बलं गजस्यन्दनवाजिपत्तिमत् गदा असि चक्र इषुभिः आर्दयत् भृशं यथा युगान्ते हुतबुक् पृथक् प्रजाः आयोधनं तद् रथबाजी कुञ्जर द्विपत्कर उष्ट्रैः अरिणा अवखण्डितैः बभौचितं मोदवहं मनस्विनाम् आक्रीडनं भूतपतेः इव उल्बणम् अथ आह पौण्ड्रकं शौरिः भो पौण्ड्रक यद्भवान् दूतवाक्येन मामाह तानि अस्त्राणि उत्सृजामि ते त्याजयिष्ये अभिधानं मे यत्त्वया अज्ञमृषाधृतं व्रजामि शरणं ते अद्य यदि न इच्छामि संयुगम् इति चित्वा चितैः बाणैः वीरतीकृत्य पौण्ड्रकं शिरः अवृच्छत् रताङ्गेन वज्रेण इन्द्रः यथा गिरेः तथा काशीपतेः कायात् शिरः उत्कृत्य पत्रिभिः न्यपातयत् काशीपुर्यां पद्मकोशमिव अनिलः एवं मत्सरिणं हत्वा पौण्ड्रकं स सुखं हरिः द्वारकाम् आविशत् सिद्धैः गीयमान कथामृतः स नित्यं भगवत् ध्यान प्रध्वस्त अखिल बन्धनः बिभ्राणश्च हरेः राजन् स्वरूपं तन्मयो अभवत् शिरः पतितम् आलोक्य राजद्वारे सकुण्डलं किमिदं कस्य वा वक्त्रम् इति संशिशिरे जनाः राज्ञः काशीपतेः ज्ञात्वा महिष्यः पुत्रबान्धवाः पौराश्च हा हता राजन् नाथ इति प्रारुदन् सुदक्षिणः तस्य सुतः कृत्वा संस्थाविधिं पितुः निहत्य पितृहन्तारं यास्यामि अपचितिं पितुः इति आत्मना अभिसन्धाय स उपाध्यायः महेश्वरं सुदक्षिणः अर्चयामास परमेण समाधिना प्रीतः अविमुक्ते भगवान् तस्मै वरम् अदात्मवः पितृहन्त्रो वद उपायं स वव्रे वरमीप्सितं दक्षिणाग्निं परिचर ब्राह्मणैः समं ऋत्विजम् आभिचार विद्यविधानेन स च अग्निः प्रमतैः वृतः साधयिष्यति सङ्कल्पम् अब्रह्मण्ये प्रयोजितः इति आदिष्टः तथा चक्रे कृष्णाय आभिचरन् व्रती ततः अग्निः उत्थितः कुण्डात् मूर्तिमान् अतिभीषणः तप्त ताम्रशिखाश्मश्रु अंगार उद्घारि लोचनः दंष्ट्राग्रभ्रुकुटी दण्ड कठोर आस्यः स्वजिह्वया आलिहन् सृक्किणी नग्नः त्रिशिकं ज्वलन् विदुन्वन् त्रिशिकं ज्वलन् पद्भ्यां तालप्रमाणाभ्यां कम्पयन् अवनीतलं सो अभ्यदावत् वृतः भूतैः द्वारकां प्रदहन् दिशः तम् आभिचार दहनम् आयान्तं द्वारका ओकसः विलोक्य तत्र सुः सर्वे वनदाहे मृगाः यथा अक्षैः सभायां क्रीडन्तं भगवन्तं भयातुराः त्राहि त्रिलोकेश वह्नेः प्रदहतः पुरं श्रुत्वा तज्जनवैक्लव्यं दृष्ट्वा स्वानां च साध्वसं शरण्यः सम्प्रहस्य आह मा भैष्ट इति अविता अस्मि अहम् सर्वस्य अन्तर्बहिः साक्षी कृत्यां माहेश्वरीं विभुः विज्ञाय तद्विघातार्थं पार्श्वस्थं चक्रम् आदिशत् तत्सूर्यकोटिप्रतिभं सुदर्शनं जज्वल्यमानं प्रलय अनलप्रभं स्वतेजसा कं ककुभः अथ रोदसी चक्रं मुकुन्द अस्त्रम् अथ अग्निम् आर्दयत् कृत्या अनलः प्रतिहतः सरथङ्गपाणेः अस्त्रवोजसा स नृप भग्नमुखः निवृत्तः वारणासीं परिसमेत्य सुदक्षिणं तं स ऋत्विजनं सम् अदहत् स्वकृतः अभिचारः चक्रं च विष्णोः तद् अनुप्रविष्टं वारणसीं
वाराणसीं स अट्टसभा आलय अपणां स गोपुर अट्टालक कोष्ठ संकुलां सकोश हस्ति अश्वरथ अन्नशालां दग्ध्वा वाराणसीं सर्वां विष्णोः चक्रं सुदर्शनं भूयः पार्श्वमुपातिष्ठत् कृष्णस्य अक्लिष्टकर्मणः य एतत् श्रावयेत्मर्त्यः उत्तमश्लोकविक्रमं समाहितः वा शृणुयात् सर्वपापैः प्रमुच्यते इति श्रीमद्भागवते महापुराणे पारमहंस्यां दशमस्कन्धे उत्तरार्धे पौण्ड्रकादिवधः नाम षट्षष्टितमोऽध्यायः। श्रीहरये नमः। अथ सप्तषष्टितमोऽध्यायः। राजोवाच भूयो अहं श्रोतुमिच्छामि रामस्य अद्भुतकर्मणः अनन्तस्य अप्रमेयस्य यद् अन्यत् कृतवान् प्रभुः। श्रीशुक उवाच नरकस्य सखा कश्चिद्विविधः नाम वानरः सुग्रीवसचिवः सोऽथ भ्राता मैन्दस्य वीर्यवान् सख्युः सः अपचितिं कुर्वन् वानरः राष्ट्रविप्लवं पुरग्राम आकरान् घोषान् अदहत् वह्निम् उत्सृजन् क्वचित् स शैलान् उत्पाट्य तैः देशान् सम् अचूर्णयत् आनर्तान् सुतरामेव यत्र आस्ते मित्रः हरिः क्वचित् समुद्रमध्यस्थः दोर्भ्याम् उत्क्षिप्य तज्जलं देशान् नाग अयुतप्राणः वेलाकूलान् अमज्जयत् आश्रमान् ऋषिमुख्यानां कृत्वा भग्नवनस्पतीन् अदूषयत् शकृत्मूत्रैः अग्नीन् वैतानिकान् खलः पुरुषान् योषितः दृप्तः श्माभृत् द्रोणी गुहासु सः निक्षिप्य च अभ्यदात् शैलैः पेशस्कारीव कीटकम् एवं देशान् विप्रकुर्वन् दूषयंश्च कुलस्त्रियः श्रुत्वा सुललितं गीतं गिरिं रैवतकं ययौ तत्र अपश्यद् यदुपतिं रामं पुष्करमालिनं सुदर्शनीय सर्वाङ्गं ललनायूतमध्यगं गायन्तं वारुणीं पीत्वा मदविह्वललोचनं विभ्राजमानं वपुषा प्रभिन्नम् इव वारणं दृष्टः शाखामृगः शाखाम् आरूढः कम्पयन् द्रुमान् चक्रे किलिकिला शब्दम् आत्मानं सम्प्रदर्शयन् तस्य दार्ढ्यं कपेः वीक्ष्य तरुण्यः जातचापलाः हास्यप्रियाः विजगसुः बलदेव परिग्रहाः ताः हेलयामास कपिः भ्रूक्षेपैः सम्मुखादिभिः दर्शयन् स्वगुदं तासां रामस्य च निरीक्षतः तं ग्राव्णा प्राहरत्क्रुद्धः बलः प्रहरताम्बरः स वञ्चयित्वा ग्रावाणं मदिराकलशं कपिः गृहीत्वा हेलयामास धूर्तः तं कोपयन् हसन् निर्भिद्य कलशं दुष्टः वासांसि आस्फालयत् बलं कदर्थीकृत्य बलवान् विप्रचक्रे मद उद्धतः तं तस्य अविनयं दृष्ट्वा देशांश्च तद् उपद्रुतान् क्रुद्धः मुसलम् आदत्त हलं च अरिजिगांसया द्विविधः अपि महावीर्यः शालमुद्यम्य पाणिना अभ्येत्य तरसा तेन बलं मूर्ध्नि अताडयत् तं तु सङ्कर्षणः मूर्ध्नि पतन्तम् अचलो यथा प्रतिजग्राह बलवान् सुनन्देन अगनच्च तं मुसल आहत मस्तिष्कः वीरेजे रक्तधारया गिरिः यथा गौरिकया प्रहारं न अनुचिन्तयन् पुनरन्यं समुक्षिप्य कृत्वा निष्पत्रम् ओजसा तेन अहनत्सु संक्रुद्धः तं बलः शतदा अचिनत् ततो अन्येन रुषा जग्ने तं चापि शतदा अचिनत् एवं युध्यन् भगवता भग्ने पुनः आकृष्य सर्वतो वृक्षान् निर्वृक्षम् अकरोत्पन्नं ततो अमुञ्चत् शिलावर्षं बलस्य उपरि अमर्षितः तत्सर्वं चूर्णयामास लीलया मुसलायुधः स बाहुताल संकाशौ मुष्टीकृत्य कपीश्वरः आसाद्य रोहिणी पुत्रं ताभ्यां वक्षसि अरुरुजत् यावदेव इन्द्रो अपि तं दोर्भ्यां त्यक्त्वा मुसललाङ्गले जत्रौ अभ्यर्दयत् क्रुद्धः सो अपतत् रुधिरं वमन् चकम्पेतेन पतता स टङ्कः
स वनस्पतिः पर्वतः कुरु शार्दूल वायुना नौरिव अम्बसि जयशब्दः नमः शब्दः साधु साधु इति च अम्बरे सुरसिद्धमुनीन्द्राणाम् आसीत् कुसुमवर्षिणा एवं निगत्य द्विविधं जगद्व्यतिकर व्यतिकर आहवं संस्तूयमानः भगवान् जनैः स्वपिरम् आविशत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे द्विविधवदो नाम सप्तषष्टितमोऽध्यायः। श्रीहरये नमः। अथ अष्टषष्टितमोऽध्यायः। श्रीशुक उवाच दुर्योधनसुतां राजन् लक्ष्मणां समितिञ्जयः स्वयंवरस्थाम् अहरत् साम्बः जाम्बवती सुतः कौरवाः कुपिताः ऊचुः दुर्विनीतः अयमर्भकः कदर्थीकृत्य नः कन्याम् अकामाम् अहरत् बलात् भद्नीत इमं दुर्विनीतं किं करिष्यन्ति वृष्णयः ये अस्मत्प्रसाद उपचितां दत्तां नः भुञ्जते महीं निगृहीतं सुतं श्रुत्वा यदि येष्यन्ति इह वृष्णयः भग्नदर्पाः शमं यान्ति प्राणाः इव सुसंयताः इति कर्णः शलः भूरिः यज्ञकेतुः सुयोधनः साम्बम् आरेभिरे बद्धुं कुरु वृद्ध अनुमोदिताः दृष्ट्वा अनुधावतः साम्बः धार्तराष्ट्रान् महारथः प्रगृह्य रुचिरं चापं तस्थौ सिंह इव एकलः तं ते जिगृच्छवः क्रुद्धाः तिष्ठ तिष्ठ इति भाषिणः आसाद्य धन्विनः बाणैः कर्ण अग्रण्यः समाकिरन् सो अपविद्धः कुरु श्रेष्ठ कुरुभिः यदुनन्दनः न अमृष्यत् तदा अचिन्त्य अर्भः सिंहः क्षुद्र मृगैः इव विस्फूर्ज्य रुचिरं चापं सर्वान् विव्याधसायकैः कर्णादीन् षड्रतान् वीरान् तावद्भिः युगपत् पृथक् चतुर्भिः चतुरः वाहान् एकेन च सारथीन् रथिनश्च महेश्वासान् तस्य तत्ते अभ्यपूजयत् तं तु ते वीरतं चक्रुः चत्वारः चतुरः हयान् एकस्तु सारथिं जग्ने चिच्छेद अन्यः शरासनं ते तं बद्ध्वा विरतीकृत्य कृष्णेन कुरवः युधि कुमारं स्वस्य कन्यां च स्वपुरं जैनः अविशन् तच्छ्रुत्वा नारद उक्तेन राजन् सञ्जातमन्यवः कुरून् प्रति उद्यमं चक्रुः उग्रसेन प्रचोदिताः सान्त्वयित्वा तु तान् रामः सन्नद्धान् वृष्णिपुङ्गवान् न ऐच्छत् कुरूणां वृष्णीनां कलिमलापहः जगाम हस्तिनापुरं रथेन आदित्यवर्चसा ब्राह्मणैः कुलवृद्धैश्च वृतः चन्द्र इव गृहैः गत्वा गजाह्वयं रामः बाह्य उपवनमास्थितः उद्धवं प्रेषयामास धृतराष्ट्रं बुभुत्सया सो अभिवन्द्य अम्बिकापुत्रं भीष्मं द्रोणं च बाह्लिकं दुर्योधनं च विधिवत् रामम् आगतम् अब्रवीत् ते अतिप्रीताः तम् आकर्ण्य प्राप्तं रामं सुहृत्तमं तम् अर्चयित्वा अभिययुः सर्वे मङ्गलपाणयः तं संगम्य यथा न्यायं गाम् अर्घ्यं च निवेदयन् तेषां ये तत्प्रभावज्ञाः प्रणेमुः शिरसा बलं बन्धून् कुशलिनः श्रुत्वा पृष्ट्वा शिवम् अनामयम् परस्परम् अथो रामः बभाषे अविक्लवं वचः उग्रसेनः क्षितीश ईशः यद्वः आज्ञापयत् प्रभुः तद् अव्यग्रधियः श्रुत्वा कुरुध्वं मा विलम्बितं यद् यूयं बहवस्तु एकं जित्वा अधर्मेण धार्मिकम् अबध्नीत अथ तन्मृष्ये बन्धूनां ऐक्यकाम्यया वीर्य शौर्य बल उन्नद्धम् आत्मशक्तिसमं वचः कुरवः बलदेवस्य निशम्य ऊचुः प्रकोपिताः अहो महच्चित्रम् इदं कालगत्या दुरत्यया आरुरुक्षन्ति उपानद्वै शिरः मुकुटसेवितं एते यौनेन सम्बद्धाः सह शय्या आसन अशनाः वृष्णयः तुल्यतां नीताः अस्मद्दत्ता नृपासनाः चामरव्यजने शङ्खम् आतपत्रं च पाण्डुरं किरीटम् आसनं शय्यां भुञ्जन्ति अस्मद् उपेक्षया
अलं यदूनां नरदेवलाञ्छनैः धातुः प्रतीपैः फणिनामिव अमृतं ये अस्मत्प्रसाद उपचिताः हि यादवाः आज्ञापयन्ति अद्य गतत्रपा पथ कथम् इन्द्रो अपि कुरुभिः भीष्मद्रोण अर्जुनादिभिः अदत्तम् अवरुन्धीत सिंहग्रस्तम् इव उरणः श्रीशुक उवाच जन्मबन्धुश्रिया उन्नद्द मदाः ते भरतर्षभ आश्राव्य रामं दुर्वाच्यम् असभ्याः पुरमाविशन् दृष्ट्वा कुरूणां दौशील्यं श्रुत्वा वाच्यानि च अच्युतः अवोचत् कोपसंरब्धः दुष्प्रेक्ष्य प्रहसन्मुहुः नूनं नानामद उन्नद्दाः शान्तिं न इच्छन्ति असाधवः तेषां हि प्रशमः दण्डः पशूनां लगुडः यथा अहो यदून्सु संरब्धान् कृष्णं च कुपितं शनैः सान्त्वयित्वा अहमेतेषां शमम् इच्छन् इह आगतः ते इमे मन्दमतयः कलह अभिरताः खलाः तं मामवज्ञाय मुहुः दुर्भाषान् मानिनः अब्रुवन् न उग्रसेनः किल विभुः भोजवृष्णि अन्धक ईश्वरः शक्रादयः लोकपालाः यस्य आदेशान् अनुवर्तिनः सुधर्मा आक्रम्यते येन पारिजातः अमर अंग्रिपः आनीय भुज्यते सो असौ न किल अध्यासन अर्हणः यस्य पादयुगं साक्षात् श्रीः उपास्ते अखिलेश्वरी स न अर्हति किल श्री ईशः नरदेव परिच्छदान् यस्य अंग्रिपङ्गजरजः किल लोकपालैः मौली उत्तमैः धृत उपासित तीर्थतीर्थं ब्रह्मा भवः अहमपि यस्य कलायाः श्रीः च उद्वहेम चिरम् अस्य नृपासनं क्व भुञ्जते कुरुभिः दत्तं भूखण्डं विष्णयः किल उपानखः किल वयं स्वयं तु कुरवः शिरः अहो ऐश्वर्यमत्थानाम् इव मानिनाम् असम्बद्धाः गिरः रूक्षाः कः सहेत अनुशासिता अद्य निष्कौरवीं पृथ्वीं करिष्यामि इति अमर्षितः गृहीत्वा हलम् उत्तस्थौ दहन्निव जगत्त्रयं लाङ्गल अग्रेण नगरम् उद्विधार्य गजाह्वयं विचकर्ष च स गंगायां प्रहरिष्यन् अमर्षितः जलयानम् इव आगूर्णं गंगायां नगरं पतत् आकृष्यमाणम् आलोक्य कौरवाः जातसंभ्रमाः तमेव शरणं जग्मुः स कुटुम्बाः जिजीविषवः स लक्ष्मणां पुरस्कृत्य साम्बं प्राञ्जलयः प्रभुं राम राम अखिल आधार प्रभावं न विदामते मूढानां नः कुबुद्धीनां शन्तुमर्हसि अतिक्रमं स्थिति उत्पत्ति अप्ययानां त्वम् एकः हेतुः निराश्रयः लोकान् क्रीडनकान् ईश क्रीडितः ते वदन्ति हि त्वमेव मूर्ध्नि इदम् अनन्त लीलया भूमण्डलं बिभर्षि सहस्रमूर्धन् अन्ते च यः स्व आत्मनि रुद्ध विश्वः शेषे अद्वितीयः परिशिष्यमाणः कोपः ते अखिल शिक्षार्थं न द्वेषात् न च मत्सरात् बिभ्रतः भगवन् सत्वं स्थिति पालन तत्परः नमस्ते सर्वभूतात्मन् सर्वशक्तिधर अव्यय विश्वकर्मन् नमस्ते अस्तु त्वां वयं शरणं गताः श्रीशुक उवाच एवं प्रपन्नैः संविघ्नैः वेपमानायनैः बलः प्रसादितः सुप्रसन्नः मा बैष्ट इति अभयं ददौ दुर्योधनः परिबर्हं कुञ्जरान् षष्टिहायनान् ददौ च 12 शतानि अयुतानि तुरङ्गमान् रथानां 600 रग्मिणां सूर्यवर्चसां दासीनां निष्ककण्ठीनां सहस्रं दुहितृवत्सलः प्रतिगृह्य तु तत्सर्वं भगवान् सात्वतर्षभः स सुतः स स्नुषः प्रागात् सुहृद्भिः अभिनन्दितः ततः प्रविष्टः स्वपुरं हलायुधः समेत्य बन्धून् अनुरक्तचेतसः शशंस सर्वं यदुपुङ्गवानां मध्ये सभायां कुरुषु स्वचेष्टितम् अद्यापि च पुरं हि एतत् सूचयत् रामविक्रमं उन्नतं दक्षिणतः गङ्गायाम् अनुदृश्यते इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे हस्तिनापुरकर्षणरूपसङ्कर्षणविजयः नाम 68तमोऽध्यायः। श्रीहरये नमः।
अथ एकोनसप्ततितमोऽध्यायः। श्रीशुकौवाच नरकं निगतं श्रुत्वा तथा उद्वाहं च योषितां कृष्णेन एकेन बह्वीनां तद्दिदृक्षुः स्म नारदः। चित्रं वद एतदेकेन वपुषा युगपत्पृथक् गृहेषु द्वयष्टसहस्रं स्त्रिया एक उदावहत् इति उत्सुकः द्वारवतीं देवर्षिः द्रष्टुमागमत्। पुष्पित उपवन आराम द्विज अळिकुलनादिताम् उत्पुल्ल इन्दीवर अम्बोज कल्हार कुमुद उत्पलैः चुरितेषु सरस्सु उच्चैः कूजितां हंससारसैः प्रसाद लक्षैः नवभिः जुष्टां स्वाटिकराजतैः महामरकतप्रज्ञैः स्वर्णरत्नपरिच्छदैः विभक्तरत्यापतचत्वार आपणैः शालासभाभिरुचिरां सुरालयैः संसिक्तमार्ग अङ्गणवीतिदेहली पतत्पताकाध्वज वारित आतपां तस्याम् अन्तःपुरं श्रीमत् अर्चितं सर्वदिष्ण्यपैः हरेः स्वकौशलं यत्र त्वष्ट्रा काष्ण्येन दर्शितं तत्र षोडशभिः सद्मसहस्रैः सम् अलङ्कृतं विवेश एकतमं शौरेः पत्नीनां भवनं महत् विष्टब्दं विद्रुमस्तम्भैः वैडूर्यफलकोत्तमैः इन्द्रनीलमयैः कुड्यैः जगत्या च आहतत्विषा वितानैः निर्मितैः त्वष्ट्रा मुक्ता धाम विलम्बिभिः दान्तैः आसनपर्यङ्कैः मणि उत्तमपरिष्कृतैः दासीभिः निष्ककण्ठीभिः सुवासोभिः अलङ्कृतं पुंभिः सकञ्जुक उष्णीष सुवस्त्रमणिकुण्डलैः रत्नप्रदीपनिकरद्युतिभिः निरस्तद्वान्तं विचित्रबलभीषु शिखण्डिनः अङ्ग नृत्यन्ति यत्र विहितागरोदोमम् अक्षैः निर्यान्तमीक्ष्य घनबुद्धयः उन्नदन्तः तस्मिन् समानगुणरूपवयः सुवेश दासी सहस्रयुतया अनुसवं गृहिण्या विप्रः ददर्श चमरव्यजनेन रुक्मदण्डेन सात्वतपतिं परिवीजयन्त्या तं सन्निरीच्य भगवान् सहसा उत्थितः श्रीपर्यङ्गतः सकलधर्मभृतां वरिष्ठः आनम्य पादयुगलं शिरसा किरीटजुष्टेन स अञ्जलिः अविविशत् आसने स्वे तस्य अविनिज्य चरणौ तदपः स्वमूर्ध्ना बिभ्रज्जगद्गुरु गुरुतरो अपि सतां पतिर्हि ब्रह्मण्यदेव इति यद्गुणनाम युक्तं तस्य एव यच्चरणशौचम् अशेषतीर्थं सम्पूज्य देव ऋषिवर्यं ऋषिः पुराणः नारायणः नरसकः विधिना उदितेन वाण्या अभिभाष्य मितया अमृतमिष्टया तं प्राह प्रभो भगवते करवामहे किम् नारद उवाच नैव अद्भुतं त्वयि विभो अखिललोकनाथे मैत्रीजनेषु सकलेषु दमक्खलानां निःश्रेयसाय हि जगत्स्थितिरक्षणाभ्यां स्वैर अवतार उर्गाय विदाम सुष्ठु दृष्टं तव अङ्घ्रियुगलं जनता अपवर्गं ब्रह्मादिभिः हृदि विचिन्त्यम् अगाधबोधैः संसारकूपपतित उत्तरण अवलम्बं ध्यायन् शरामि गृहाण यथा स्मृतिः स्यात् तथा अन्यत् आविशद्गृहं कृष्णपत्न्याः स नारदः योगेश्वरेश्वरस्य अङ्गयोगमाया विवित्सया दीव्यन्तम् अक्षैः तत्रापि प्रियया च उद्धवेन च पूजितः परया भक्त्या प्रत्युत्थान आसनादिभिः पृष्ठश्च अविदुषा इव असौ कदा आयातः भवानिति क्रियते किं नु पूर्णानाम् अपूर्णैः अस्मदादिभिः अथापि ब्रूहीणः ब्रह्मन् जन्म एतत् शोभनं कुरु सतो विस्मितः उत्थाय तूष्णीम् अन्यत् अगात् गृहं तत्रापि अचष्ट गोविन्दं लालयन्तं सुतान् शिशून् ततो अन्यस्मिन् गृहे अपश्यन् मज्जनाय कृत उद्यमं
जुह्वन्तं च वितान् अग्नीन् यजन्तं पञ्चभिः मकैः भोजयन्तं द्विजान् क्वापि भुञ्जानम् अवशेषितं क्वापि सन्ध्याम् उपासीनं जपन्तं ब्रह्म वाग्यतम् एकत्र च असि चर्मभ्यां चरन्तम् असिवर्त्मसु अश्वैः गजैः रथैः क्वापि विचरन्तं गदाग्रजं क्वचित् शयानं पर्यङ्के स्तूयमानं च बन्दिभिः मन्त्रयन्तं च कस्मिंश्चित् मन्त्रिभिश्च उद्धवादिभिः जलक्रीडारतं क्वापि वारमुख्या अबलावृतं कुत्रचित् द्विजमुखेभ्यः ददतं गाहासु अलङ्कृताः इतिहासपुराणानि शृण्वन्तं मङ्गलानि च हसन्तं हास्यकथया कदाचित् प्रियया गृहे क्वापि धर्मं सेवमानम् अर्थकामौ च कुत्रचित् ध्यायन्तम् एकमासीनं पुरुषं प्रकृतेः परं शुश्रूषन्तं गुरून् क्वापि कामैः भोगैः सपर्यया कुर्वन्तं विग्रहं कैश्चित् सन्धिं च अन्यत्र केशवं कुत्रापि सह रामेण चिन्तयन्तं सतां शिवं पुत्राणां दुहितॄणां च काले विद्धि उपयापनं द्वारैः वीरैः तत्सदृशैः कल्पयन्तं विभूतिभिः प्रस्थापन आनयनैः अपत्यानां महोत्सवान् वीक्ष्य ईश्वरस्य येषां लोकाः विसस्मिरे यजन्तं सकलान् देवान् क्वापि क्रतुभिः ऊर्जितैः पूर्तयन्तं क्वापि धर्मं कूप आराममठादिभिः चरन्तं मृगयां क्वापि हयमारुह्य सैन्धवं घ्नन्तं ततः पशून् मेद्यान् परीतं यदुपुङ्गवैः अव्यक्तलिङ्गं प्रकृतिषु अन्तःपुरगृहादिषु क्वचित् चरन्तं योगेशं तत्तद्भाव बुभुत्सया अथ उवाच हृषीकेशं नारदः प्रहसन्निव योगमाया उदयं वीक्ष्य मानुषीं ईयुषः गतिं विदाम योगमायाः ते दुर्दर्शाः अपि मायिनां योगेश्वरात्मनिर्बाधा भवत्पादनिषेवया अनुजानीहि मां देव लोकांस्ते यशसा आप्लुतान् पर्यटामि तव उद्गायन् लीलां भुवनपावनीं श्रीभगवानुवाच ब्रह्मन् धर्मस्य वक्ता अहं कर्ता तद् अनुमोदिता तत्शिक्षयन् लोकम् इमम् आस्थितः पुत्रमाकिदः श्रीशुकउवाच इति आचरन्तं सद्धर्मान् पावनान् ग्रहमेदिनां तमेव सर्वगृहेषु सन्तम् एकं ददर्शः कृष्णस्य अनन्तवीर्यस्य योगमायामहोदयं मुहुः दृष्ट्वा ऋषिः अभूत् विस्मितः जातकौतुकः इति अर्थकामधर्मेषु कृष्णेन श्रद्धित आत्मना सम्यक् सभाजितः प्रीतः तमेव अनुस्मरन् ययौ एवं मनुष्यपदवीमनुवर्तमानः नारायणः अखिलभवाय गृहीतशक्तिः रेमे अङ्ग षोडशसहस्रभराङ्गनानां सव्रीडसौहृदनिरीक्षणहासजुष्टः यानि इह विश्वविलय उद्भव वृत्तिहेतुः कर्मणि अनन्यविषयाणि हरिश्चकार यस्तो अङ्ग गायति शृणोति अनुमोदते वा भक्तिः भवेत् भगवती हि अपवर्गमार्गे इति श्रीमद्भागवते महापुराणे पारमहंससंहितायां दशमस्कन्धे उत्तरार्धे कृष्णगार्हस्थ्यदर्शनं नाम एकोनसप्ततितमोऽध्यायः श्रीहरये नमः। अथ सप्ततितमोऽध्यायः श्रीशुक उवाच अथ उषसि उपवृत्तायां कुक्कुटान् कूजतो अशपन् गृहीतकण्ठ्यः पतिभिः माधव्यः विरहातुराः वयांसि अरूरुवन् कृष्णं बोधयन्तीव वन्दिनः गायत्सु अलिषु अनिद्राणि मन्दारवरवायुभिः मुहूर्तं तं तु वैदर्भी न अमृष्यत् अतिशोभनं परिरम्भण विश्लेषात् प्रियबाहु अन्तरं गता बाह्वोः ब्राह्मे मुहूर्ते उत्थाय वारी उपस्पृश्य माधवः दद्यौ प्रसन्नकरणः आत्मानं तमसः परं
एकं स्वयं ज्योतिः अनन्यम् अव्ययं स्वसंस्थया नित्यनिरस्तकल्मषं ब्रह्माख्यम् अस्य उद्भवनाशहेतुभिः स्वशक्तिभिः लज्जितभावनिर्वृतिम् अथ आप्लुत अम्बसि अमले यथाविधि क्रियाकलापं परिदाय वाससि चकार सन्ध्या उपगमादिसत्तमः हुत अनलः ब्रह्मजजापवाग्यतः उपस्थाय अर्कम् उद्यन्तं तर्पयित्वा आत्मनः कलाः देवान् ऋषीन् पितॄन् वृद्धान् विप्रान् अभ्यर्च्य च आत्मवान् धेनूनां रुक्मशृङ्गीणां साध्वीनां मौक्तिकस्रजां पयस्विनीनां गृष्ठीनां सवत्सानां सुवाससां ददौरूप्यकुर अग्राणां क्षौम अजिनतिलैः सह अलङ्कृतेभ्यः विप्रेभ्यः बद्धं दिने दिने गो विप्र देवता वृद्ध गुरून् भूतानि सर्वशः नमस्कृत्य आत्मसम्भूतिः मङ्गलानि अस्पृशत् आत्मानं भूषयामास नरलोकविभूषणं वासोभिः भूषणैः स्वीयैः दिव्यस्रक् अनुलेपनैः अवेक्ष्य आज्यं तथा आदर्शं गो वृष द्विजदेवताः कामांश्च सर्ववर्णानां पौर अन्तःपुरचारिणां प्रदाभ्य प्रकृतिः कामैः प्रतोष्य प्रत्यनन्दत संविभज्य अग्रतः विप्रान् स्रक् ताम्बूल अनुलेपनैः सुहृदः प्रकृतिः दारान् उपायुङ्क्त ततः स्वयं तावत् सूत उपानीय स्यन्दनं परम अद्भुतं सुग्रीवाद्यैः हयैः युक्तं प्रणम्य अवस्थितः अग्रतः गृहीत्वा पाणिना पाणिसारथेः तम् अथ आरुहत् सात्यकी उद्धव संयुक्तः पूर्व अद्रिम् इव भास्करः ईक्षितः अन्तःपुरस्त्रीणां सव्रीड प्रेमवीक्षितैः कृष्णाद्विसृष्टः निरगात् जातहासः हरन्मनः सुधर्माख्यं सभां सर्वैः वृष्णिभिः परिवारितः प्राविशद्यन्निविष्टानां न सन्ति अङ्गषडूर्मयः तत्र उपविष्टः परम आसने विभुः बभौ स्वभासा ककुभः अवभासयन् वृतः नृसिंहैः यदुभिः यदुत्तमः यथा उडुराजः दिवि तारकागणैः तत्र उपमन्त्रिणः राजन् नानाहास्यरसैः विभुम् उपतस्तुः नटाचार्याः नर्तक्य ताण्डवैः पृथक् मृदङ्गवीणा मुरज वेणुतालधरस्वनैः ननृतुः जगुः तुष्टुवुश्च सूतमागधवन्दिनः तत्र आहुः ब्राह्मणाः केचित् आसीनाः ब्रह्मवादिनः पूर्वेषां पुण्ययशसां याज्ञां च अकथयन् कथाः तत्र एकः पुरुषः राजन् आगतः अपूर्वदर्शनः विज्ञापितः भगवते प्रीतिहारैः प्रवेशितः स नमस्कृत्य कृष्णाय परेशाय कृत अञ्जलिः राज्ञाम् आवेदयत् दुःखं जरासन्ध निरोधजं ये च दिग्विजये तस्य सन्नतिं न ययुः नृपाः प्रसह्य रुद्धाः तेन आसन् अयुते द्वे गिरिव्रजे कृष्ण कृष्ण अप्रमेयात्मन् प्रपन्न भयभञ्जन वयं त्वां शरणं यामः भवभीताः पृथग्धियः लोकः विकर्मनिरतः कुशले प्रमत्तः कर्मणि अयं त्वदुदिते भवदर्चने स्वे यः तावद् अस्य बलवान् इह जीवित आशां सद्यश्चिनत्ति अनिमिषाय नमोऽस्तु तस्मै लोके भवान् जगत्यिनः कलया अवतीर्णः सद्रक्षणाय कलनिग्रहाय च अन्यः कश्चित् त्वदीयम् अतियाति निदेशम् ईश किं वा जनः स्वकृतं पृच्छति तन्न विद्मः स्वप्नायितं नृपसुखं परतन्त्रम् ईश शश्वद्भयेन मृतकेन दुरं वहामः हित्वा तदात्मनि सुखं त्वद् अनीह लभ्यं क्लिश्यामहे अतिकृपणाः तव मायया इह तन्नः भवान् प्रणतशोकहर अङ्घ्रियुग्मः बद्धान् वियुङ्क्ष्व मागध आह्वय कर्मपाशात् यः भूभुजः अयुत मतङ्गज वीर्यम् एकः बिभ्रद्रुरोधभवने मृगराडिव आवीः यः वै त्वया द्विनवकृत्व
उदात्तचक्र भग्नः मृदे खलु भवन्तम् अनन्तवीर्यं जित्वा नृलोकनिरतं सकृत् ऊढदर्पः युष्मत्प्रजा रुजति नः अजित तद्विदेहि दूत उवाच इति मागधसमृद्धाः भवद्दर्शनकाङ्क्षिणः प्रपन्नाः पादमूलं ते दीनानां संविधीयतां श्रीशुक उवाच राजदूते ब्रुवति एवं देवर्षिः परमद्युतिः बिभ्रत्पिङ्गजटाभारं प्रादुरासीत् यथा रविः तं दृष्ट्वा भगवान् कृष्णः सर्वलोकेश्वरेश्वरः ववन्द उत्थितः शीष्णा स सभ्यः स अनुगः मुदा स भाजयित्वा विधिवत् कृत आसनपरिग्रहं बभाषे सुनृतैः वाक्यैः श्रद्धया तर्पयन् मुनिम् अपि स्विद् अद्य लोकानां त्रयाणाम् अकुतोभयं ननु भूयान् भगवतः लोकान् पर्यटतो गुणः न हि ते अविदितं किञ्चित् लोकेषु ईश्वरकर्तृषु अथ पृच्छामहे युष्मान् पाण्डवानां चिकीर्षितं श्रीनारद उवाच दृष्टा मया ते बहुशः दुरत्यया माया विभो विश्वसृजश्च मायिनः भूतेषु भूमञ्चरतः स्वशक्तिभिः वह्नेः इव छन्नरुचः न मे अद्भुतं तव ईहितं को अर्हति साधु वेदितुं स्वमायया इदं सृजतः नियच्छतः यद्विद्यमान आत्मतया अवभासते तस्मै नमस्ते स्वविलक्षण आत्मने जीवस्य यः संसरतः विमोक्षणं न जानतः अनर्थवहात् शरीरतः लीलावतारैः स्वयशः प्रदीपकं प्राज्वालयत् त्वां तम् अहं प्रपद्ये अथापि आश्रावये ब्रह्म नरलोकविडम्बनं राज्ञः पैतृष्वसेयस्य भक्तस्य च चिकीर्षितं यच्छति त्वां मकेन्द्रेण राजसूयेन पाण्डवः पारमेष्ट्य कामः नृपतिः तद्भवान् अनुमोदतां तस्मिन् देव क्रतुवरे भवन्तं वै सुरादयः दिदृक्षवः समेष्यन्ति राजानश्च यशस्विनः श्रवणात् कीर्तनाद्यानात् पूयन्ते अन्ते वसायिनः तव ब्रह्ममयस्य ईशा किम् उत ईक्षा अविमर्शिनः यस्य अमलं दिवि यशः प्रथितं रसायां भूमौ च ते भुवनमङ्गलदिग्वितानं मन्दाकिनीति दिवि भोगवती इति च अधः गङ्गा इति च इह चरणाम्बु पुनाति विश्वं श्रीशुक उवाच तत्र तेषु आत्मपक्षेषु अगृह्णत्सु विजिगीषया वाचः पेशैः स्मयन् नृत्यम् उद्धवं प्राह केशवः श्रीभगवानुवाच त्वं हीनः परमं चक्षुः सुहृत् मन्त्रार्थ तत्त्ववित् तथा अत्र ब्रूहि अनुष्ठेयं श्रद्दद्मः करवामतं तत् इति उपामन्त्रितः भर्त्रा सर्वज्ञेन अपि मुग्धवत् निदेशं शिरसा आदाय उद्धवः प्रत्यभाषत इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे भगवद्ध्यानविचारे 77तमोऽध्यायः। श्रीहरये नमः।